अथ विंशोऽध्यायः। हरिः ओं। क्षत्रस्य जोनिरसि क्षत्रस्य नाभिरसि मात्वा हिग्गूसीन्मामा हिग्गूसीः निखसादधृतव्रतो वरुणः पस्त्यास्वा साम्राज्याय सुक्रतुः मृत्योः पाहि विद्योत्पाहि देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् अश्विनोर्भैखज्येन तेजसे ब्रह्मवर्चसा विखिञ्चामि सरस्वत्यै भैखज्येन वीर्यायान्नाद्याया विखिञ्चामीन्द्रस्येन्द्रियेण बलाय श्रियै जशसे विखिञ्चामि कोऽसि कतमोऽसि कस्मै त्वा कायत्वा सुश्लोकसुमङ्गलसत्यराजन्न शिरो मे श्रीर्जशो मुखं द्विखिः केशाश्च श्मश्रूणि राजा मे प्राणो अमृतगु सम्राट् चक्षुर्विराट् श्रोत्रम् जिह्वा मे भद्रं वाङ्महो मनो मन्युः स्वराड्भामः मोदाः प्रमोदा अङ्गुलीरङ्गानि मित्रं मे सहः बाहू मे बलमिन्द्रियगुहस्तौ मे कर्मवीर्यम् आत्मा क्षत्रमुरो मम पृष्टिर्मे राष्ट्रमुदरमग्गुसौग्रीवाश्च श्रोणी ऊरु अरत्नीजानुनि विशो मेऽङ्गानि सर्वतः नाभिर्मे चित्तं विज्ञानं पायुर्मे पचितिर्भसत आनन्दनन्दावाण्डौ मे भगः सौभाग्यं पसः जङ्घाभ्यां पद्भ्यां धर्मोऽस्मि विशिराजा प्रतिष्ठितः प्रतिक्षत्रे प्रतिष्ठामि राष्ट्रे प्रत्यश्वेखु प्रतिष्ठामि गोखु प्रत्यङ्गेखु प्रतिष्ठाम्यात्मन् प्रतिप्राणेखु प्रतिष्ठामि पुष्टे प्रतिद्यावा पृथिव्योः प्रतिष्ठामि जज्ञे त्रया देवा एकादशत्रयस्त्रिगुषाः सुरा दशः बृहस्पतिपुरोहिता देवस्य सवितुः सवे देवा देवैरभन्तु माम् प्रथमाद्वितीयैर्द्वितीयास्त्रेतीयैस्त्रेतीयाः सत्येन सत्यं जज्ञेन जज्ञो जजुर्भिर्जजुगुहि सामभिः सामाञ्जृग्भिर्ऋचः पुरोनुवाक्याभिः पुरोनुवाक्या जज्जाभिर्जज्जबहट्कारैर्बहट्कारा आहुतिभिराहुतयो मे कामान् समृद्धयन्तु भूः स्वाहा लोमानि प्रयतिर्मम त्वं म आनतिरागतिः माग्गुसम् उपनतिर्वस्वस्थिमज्जाम आनतिः जद्देवा देवहेडनन्देवासश्चक्रेमाभयम् अग्निर्मा तस्मादेन सो विश्वान्मुञ्चत्वगुहसः जदि दिवा जदि नक्तमेनाग्गुसि चक्रेमाभयम् वायुर्मा तस्मादेन सो विश्वान्मुञ्चत्वगुहसः जदि जाग्रद्यदि स्वप्न एनाग्गुसि चक्रेमाभयम् सूर्यो मा तस्मादेन सो विश्वान्मुञ्चत्वगुहसः जद्ग्रामे जदरण्ये जत्सभायां जदिन्द्रिये जच्छूद्रे जदर्जे जदेनश्चक्रेमाभयं जदेकस्याधिधर्मणि तस्यावयजनमसि जदापो अग्न्या इति वरुणेति शपामहे ततो वरुणनो मुञ्च अवबृधनिचुं पुणनिचेरुरसि निचुं पुनः अवदेवैर्देवकृतमेनो यक्ष्यवमर्त्यैर्मर्त्यकृतं पुरुराव्णो देवरिखस्पाहि समुद्रे ते हृदयमप्स्वन्तः सन्त्वाभिषन्त्वोखधीरुतापः सुमित्रियान आप ओखदयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोस्मान्द्वेष्टिजञ्जव्वयन् द्विक्मः द्रुपदादिव मुमुचानः स्विन्नः स्नातोमलादिव पूतं पवित्रेणे वाज्यमापः शुन्धन्तु मैनसः उद्वयन्तमसस्परिस्वः पश्यन्त उत्तरम्
देवं देवत्रा सूर्यमगन्मज्योतिरुत्तमम् अपो अद्यान्वचारि खग्गूरसेन समसृक्ष्महि पयस्वानघ्न आगमन्तं मासग्गुस्रेजव्रचसा प्रजया च धनेन च एधोस्ये दिखीमहि समिदसि तेजोऽसि तेजोमयि देहि समाववर्ति पृथिवी समुखाः समुसूर्जः समुविश्वमिदं जगद वैश्वानर्ज्योतिर्भूयासं विभून् कामान् व्यष्णवै भूः स्वाहा अभ्यादधामि समिधमग्ने व्रतपते त्वयि व्रतं च श्रद्धं चोपैमीन्धे त्वादीक्षितोऽहम् जतर ब्रह्मचक्षतरं च सम्यं चौचरतः सह तल्लोकं पुण्यं प्रज्ञेखं जत्र देवाः सहाग्निनां जत्रेन्द्रश्च वायुश्च सम्यं चौचरतः सह तल्लोकं पुण्यं प्रज्ञेखं जत्र सेदिर्न विद्यते अग्गुषु नादे अग्गुषुः पृच्छतां परुखा परुः गन्धस्ते सोममवतु मदाय रसो अच्युतः सिञ्चन्ति परिखिञ्चन्ति सिञ्चन्ति पुनन्ति च सुरायै बभ्रवै मदे किन्त्वोद्भदति किन्त्वः धानावन्तं करं भिणमपूपवन्तमुक्थिनम् इन्द्रप्रातर्जुहस्वनः बृहदिन्द्राय गायतमरुतो वृत्रहन्तमम् जेन ज्योतिरजनयन्नृता वृधो देवं देवाय जाग्रवी अध्वर्जो अद्रिभिः सुतग्गु सोमं पवित्र आनय पुनाहीन्द्राय पातवे जो भूतानामधिपतिर्यस्मिन् लोका अधिश्रिताः ज ईशे महतो महंस्तेन गृह्णामि त्वामहं मयि गृह्णामि त्वामहम् उपयामगृहीतोऽस्य श्विभ्यान्त्वा सरस्वत्यै त्वेन्द्राय त्वा सूत्राम्ण एकतेजोनिरश्विभ्यान्त्वा सरस्वत्यै त्वेन्द्राय त्वा सूत्राम्णे प्राणपामे अपानपाश्चक्षुपाः श्रोत्रपाश्च मे वाचो मे विश्ववेखजो मनसो सिद्धिलायकः अश्विना क्रेतस्य ते सरस्वती क्रेतस्येन्द्रेण सूत्राम्णा क्रेतस्य उपहूतस्य भक्षयामि समिद्ध इन्द्र उखसामनीके पुरोरुचा पूर्वकृद्वा वृधानः त्रिवृद्देवैस्त्रिगुशता वज्रबाहुर्जघान व्रत्रं विदुरोभवार नराशग्गुसः प्रतिशूरो मिमानस्तनूनपात्प्रति यज्ञस्य धाम गोभिर्वपावन्मधुना समञ्जन् हिरण्यैश्चन्द्री जजति प्रचेताः ईडितो देवैर्हरिवां अभिष्टिराजुह्वानो हविखा श्रद्धमानः पुरन्दरो गोत्रभिद्वज्रबाहुरायातु जुद्दमुपनो जुखाणः जुखाणो बर्हिर्हरिवन्न इन्द्रः प्राचीनग्गुसीदत्प्रदिशा पृथिव्याः उर्प्रधाः प्रथमानग्गुस्यो नमादित्यैरक्तं वसुभिः सजोखाः इन्द्रन्दुरः कवख्यो धावमानवृखाणञ्जन्तु जनयः सुपत्नीः द्वारो देवीरभितो विश्रयन्तग्गुसुवीरभीरं प्रथमानामहोभिः उखासा नक्ता बृहती बृहन्तं पयस्वती सुदुघे शूरमिन्द्रम् तन्तुं ततं पेशसा संभयन्ती देवानां देवं जजतः सुरुक्मे दैव्यामिमानामनुखः पुत्रा होताराविन्द्रं प्रथमा सुवाचा मूर्धन्यज्ञस्य मधुना दधान प्राचीनं ज्योतिरे हविखा-वृधातः तिस्रो देवीरे हविखा-वृधमाना इन्द्रञ्जुखाणा जनयो न पत्नीः अच्छिन्नन्तं पयसा सरस्वतीडा देवी भारती विश्वतुर्तिः
त्वष्टा ददच्छुखममिन्द्राय वृष्णे पाकोच्चष्टुर्जशसे पुरूणि वृखा जजन्वृखणं भूरिरेतामूर्धन् यद्दस्य समनक्तु देवान्न वनस्पतिरवसृष्टो न पाशैस्त्मन्या समञ्जन्छमिता न देवः इन्द्रस्य हव्यैर्जठरं प्रेणानः स्वधाति जद्दं मधुना घृतेन स्तोकानामिन्दुं प्रतिशूर इन्द्रो वृखायमाणो वृखवस्तुराखाट घृतपृखा मनसा मोदमानाः स्वाहा देवा अमृतामादयन्तम् आयात्विन्द्रो वस उपन इह स्तुतः सधमादस्तु शूरः भावृधानस्तविखीर्जस्य पूर्वेर्द्यौर्नक्षतरमभिभूतिपुख्यात आन इन्द्रो दूरादान आसादविष्टिकृदवसे जासदुग्रह ओजिष्ठेभिर्नृपतिर्वज्रबाहुः संगे समत्सु दुर्वाणिः प्रेतन्युन्न आन इन्द्रो हरिभिर्जात्वच्छर्वाचीनो वसेराधसे च तिष्ठाति वज्रीमघवाभिरप्षीमञ्जद्दमनुनो वाजसादौ त्रातारमिन्द्रमवितारमिन्द्रगुहवे हवे सुहवगुशूरमिन्द्रम् हवयामि शक्रं पुरुहूतमिन्द्रगुजवस्तिनो मघवाधात्विन्द्रः इन्द्रः सुत्रामास्ववां अवोभिः सुमृडीको भवतु विश्ववेदाः बाधतान्द्वेखो अभयं गृणोतु सुवीर्यस्य पतयः स्याम तस्य वयग्गु सुमतौ जज्ञियस्यापि भद्रे सौमनसे स्याम ससूत्रामास्ववां इन्द्रो अस्मे आराच्यद्वेखः स नु तर्जुयोतु आमन्द्रैरिन्द्रहरिभिर्जाहि मयूररोमभिः मत्वा केचिन्नियमन्विन्नपाशिनोति धन्वेवतां इहि एवेदिन्द्रं वृषणं वज्रबाहुं वसिष्ठासो अभ्यर्चन्तर्कैः स नस्तुतो भैरवद्धातु गोमद्यूयं पात स्वस्तिभिः सदा नः समिद्धो अग्निरश्विना तप्तो घर्मो विराट्सुतः दुहे धेनुः सरस्वती सोमग्गु शुक्रमिहेन्द्रियम् तनूपा बिखजा सुतेष्विनो भा सरस्वती मध्वारजाग्गुसिन्द्रियमिन्द्राय पथिभिर्वहन्न इन्द्रायेन्दुग्गु सरस्वती नाराशग्गुसेननग्नहुम् अधातामश्विना मधुभेखजं बिखजासुदे आजुह्वाना सरस्वतीन्द्रायेन्द्रियाणि विर्जम् ईडाभिरश्विना विखग्गु समूर्जग्गु सग्गुरहिन्दधुः अश्विनानमुचेः सुतग्गु सोमग्गु शुक्रं परिसृतां सरस्वती तमा भरद्बर्हिखेन्द्राय पातवे कवख्यो न व्यचस्वतीरश्विभ्यन्न दूरो दिशः इन्द्रो न रोदसी उभे दुहे कामान् सरस्वती उखासानक्तमश्विना दिवेन्द्रगुसायमिन्द्रियैः सञ्जानाने सुपेशसा समञ्जाते सरस्वत्यां पातन्नो अश्विना दिवा पाहि नक्तग्गु सरस्वती दैव्या होतारा बिखजा पातमिन्द्रगु सचासुते तिस्रस्त्रेदा सरस्वत्यश्विना भारतीडा तीव्रं परिसृता सोममिन्द्राय सुखुर्मदम् अश्विना भेखजं मधुभेखजन्नः सरस्वती इन्द्रित्वष्टा जशः श्रियगुरूपगुरूपमधुः सुते ऋतुधेन्द्रो वनस्पतिः शशमानः परिसृताम् कीलालमश्विभ्यां मधुदुहे धेनुः सरस्वती गोभिर्न सोममश्विनामासरेण परिसृतां समधातग्गु सरस्वत्या स्वाहेन्द्रे सुतं मधु
अश्विना हविरिन्द्रियन्नमुचिर्धिया सरस्वती आशुक्रमासुराद्वसुमघमिन्द्राय जब्रिरे जमश्विना सरस्वती हविखेन्द्रमवर्धयन्न सबिभेदबलं मघन्नमुचावासुरे सजा तमिन्द्रं पशवः स चाश्विनो भा सरस्वती दधाना अभ्यनुखत हविखा जज्ञ इन्द्रियैः ज इन्द्र इन्द्रियं ददुः सविदा वरुणो भगः ससूत्रमा हविक्पतिर्जजमानाय षश्चत सविदा वरुणो ददद्यजमानाय दाशुखे आदत्तनमुचैर्वसुसूत्रमा बलमिन्द्रियम् वरुणः क्षत्रमिन्द्रियं भगेन सविताश्रियम् सूत्रमा जशसा बलन्दधाना जज्ञमाशत अश्विना गोभिरिन्द्रियमश्वेभिर्वीर्यं बलम् हविखेन्द्रगु सरस्वती यजमानमवर्धयन् ताना सत्यासुपेशसा हिरण्यवर्तनी नरा सरस्वती हविकमतीन्द्रकर्मसुनोवत ताभिखजासु कर्मणा सा सुदुघा सरस्वती सभृतरहा शतक्रतुरिन्द्राय दधुरिन्द्रियम् जुवग्गुसुराममश्विनानमुचावासुरे स च विपिपानाः सरस्वतीन्द्रं कर्म स्वावत पुत्रमिव पितरावश्विनोभेन्द्रावधुः काव्यैर्दग्गूसनाभिः जत्सुरामं व्यपिबः शचीभिः सरस्वती त्वामघवन्न पिष्णक जस्मिन्नश्वास रेखभास उक्षणोभषा मेघा अवसृष्टा स आहुताः कीलालपे सोमपृष्ठाय वेदसे हृदामतिञ्जनय चारुमग्नये अहव्यग्ने हविरास्येते सरुचिवघृतं वीव सोमः वाजसनिगूरयिमस्मे सुवीरं प्रशस्तं देहि जशसं बृहन्तम् अश्विना तेजसा चक्षुः प्राणेन सरस्वती वीर्यम् वाचेन्द्रो बलेनेन्द्राय दधुरिन्द्रियम् गोमदूखुणा सत्याश्वावद्यातमश्विना वर्तिरुद्रा नृपाज्यम् नयत्परोऽनन्तर आदधरेखद्वरेखन्वसु दुः षग्गुसो मर्त्योरिपुः तान आवोढमश्विनारयिं पिशङ्गसन्दृशम् दिष्ण्याब्बरिवो विदम् आवकानः सरस्वती वाजिभिर्वाजिनीवती जद्दं वष्टुधिया वसुः चोदयित्रीषु नृतानां चेतन्ती सुमतीनाम् जद्नन्दधे सरस्वती महो अर्णः सरस्वती प्रचेतयति केतुना धियो विश्वा विराजति इन्द्राया हि चित्रभानो सुता इमे त्वायवः अन्वीभिस्तना पूता सह इन्द्राया हि धिये खितो विप्रजूतः सुतावतः उपब्रह्माणि भागतः इन्द्राया हि तुजान उपब्रह्माणि हरिवः सुते दधिख्वनश्च नः अश्विना पिबतां मधु सरस्वत्या सजोखसा इन्द्रः सूत्रामावृत्रः जुखन्ताग्गु सौम्यं मधु हरिः ॐ इमं मे।